श्रीमद्रामायणे आदिकाव्ये बालकांडे पञ्चदशसर्गः मेधावी तु ततो ध्यात्वा सकिञ्चिदिदमुत्तरं लब्धसंज्ञस्ततस्तं तु वेदज्ञो नृपमब्रवीत् इष्टिं तेऽहं करिष्यामि पुत्रीयां पुत्रकारणात् अथर्वशिरसि प्रोक्तैः मन्त्रैः सिद्धां विधानतः ततः प्राक्रमदिष्टिं तां पुत्रीयां पुत्रकारणात् जुहावचाग्नौ तेजस्वी मन्त्रदुष्टेन कर्मणा ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः भागप्रतिग्रहार्थं वै समवेता यथाविधि ताः समेत्य यथा न्यायं तस्मिन् सदसि देवताः अब्रुवन् लोककर्तारं ब्रह्माणं वचनं महत् भगवन् त्वत्प्रसादेन रावणो नाम राक्षसः सर्वान्नो बाधते वीर्यात् शासितुं तं न शक्नुमः त्वया तस्मै वरो दत्तः प्रीतेन भगवन् पुरा मानयन्तश्च तं नित्यं सर्वं तस्य क्षमामहे उद्वेजयति लोकान् स्त्रीन् उच्छ्रितान् वेष्टि दुर्मतिः शक्रं त्रिदश राजानं प्रदर्शयितुमिच्छति ऋषीन् यक्षान् सगन्धर्वान् असुरान् ब्राह्मणांस्तथा अतिक्रामति दुर्धर्षो वरदानेन मोहितः नैनं सूर्यः प्रतपति पार्श्वे वाति न मारुतः चलोर्मिमालीतं दृष्ट्वा समुद्रोऽपि न कम्पते तन्महन्नो भयं तस्मात् राक्षसाद्घोरदर्शनात् वधार्थं तस्य भगवन् उपायं कर्तुमर्हसि एवमुक्तः सुरैः सर्वैः चिन्तयित्वा ततोऽब्रवीत् हन्तायं विदितस्तस्य वधोपायो दुरात्मनः तेन गन्धर्वयक्षाणां देवदानवरक्षसाम् अवध्योऽस्मीति वागुक्ता तथेत्युक्तं च तन्मया नाकीर्तयदवज्ञानात् तद्रक्षो मानुषान् प्रति तस्मात् समानुषाद्वध्यः मृत्युर्नान्योऽस्य विद्यते एतच्छ्रुत्वा प्रियं वाक्यं ब्रह्मणा समुदाहृतं सर्वे महर्षयो देवाः प्रहृष्टाः ते भवंस्तदा एतस्मिन्नन्तरे विष्णुः उपयातो महाद्युतिः शङ्खचक्रगदापाणिः पीतवासा जगत्पतिः ब्रह्मणा च समागम्य
तत्र तस्थौ समाहितः तमब्रुवन् सुराः सर्वे समभिष्टूय सन्नताः त्वां नियोक्ष्यामहे विष्णो लोकानां हितकाम्यया राज्ञो दशरथस्य त्वम् अयोध्याधिपतेः प्रभोः धर्मग्नस्य वदान्यस्य महर्षिसमतेजसः तस्य भार्यासु तिसृषु ह्रीश्रीकीत्युपमासु च विष्णो पुत्रत्वमागच्छ कृत्वात्मानं चतुर्विधं तत्र त्वं मानुषो भूत्वा प्रवृद्धं लोककण्टकम् अवध्यं दैवतैर्विष्णो समरे जहि रावणं सहि देवांश्च गन्धर्वान् सिद्धांश्च मुनिसत्तमान् राक्षसो रावणो मूर्खः वीर्योत्सेकेन बाधते ऋषयश्च ततस्तेन गन्धर्वाप्सरसस्तथा क्रीडन्तो नन्दनवने क्रूरेण किल हिंसिताः वधार्थं वयमायाताः तस्य वै मुनिभिः सह सिद्धगन्धर्वयक्षाश्च ततस्त्वां शरणं गताः त्वं गतिः परमा देव सर्वेषां नः परन्तप वधाय देवशत्रूणां नृणां लोके मनः कुरु एवमुक्तस्तु देवेशः विष्णुः त्रिदश पुङ्गवः पितामहपुरोगांस्तान् सर्वलोकनमस्कृतः अब्रवीत्रिदशान् सर्वान् समेतान् धर्मसंहितान् भयं त्यजत भद्रं वः हितार्थं युधि रावणं सपुत्रपौत्रं सामात्यं समित्रज्ञातिबान्धवं हत्वा क्रूरं दुरात्मानं देवर्षीणां भयावहं दशवर्षसहस्राणि दशवर्षशतानि च वत्स्यामि मानुषे लोके पालयन् पृथिवीमिमाम् एवं दत्त्वा वरं देवः देवानां विष्णुरात्मवान् मानुषे चिन्तयामास जन्मभूमिमथात्मनः ततः पद्मपलाशाक्षः कृत्वात्मानं चतुर्विधं पितरं रोचयामास तथा दशरथं रूपम् ततो देवाः स गन्धर्वाः सरुद्राः साप्सरोगणाः स्तुतिभिः दिव्यरूपाभिः तुष्टुः मधुसूदनम् तमुद्धतं रावणमुग्रतेजसं प्रवृद्धदर्पं त्रिदशेश्वरद्विषं विरावणं साधु तपस्विकण्टकं तपस्विनामुद्धर तं भयावहम् तमेव हत्वा सबलं सबान्धवं विरावणं रावणमग्र्यपौरुषं स्वलोकमागच्छ गतज्वरश्चिरं सुरेन्द्रगुप्तं गतदोषकल्मषम् इति श्रीमद्रामायणे आदिकाव्ये बालकाण्डे पञ्चदशः सर्गः।